विकदायकं पापनाशकम् भवसमीठितं यस्य नाम तं पवनसूनुना सेवितं सदा दशरथात्मजं जाममाश्रये निशिचरद्युषं कीर्तिचन्द्रिका ശിശിരിതിളക്ഷോണിമണ്ഡലം അശരണവന പ്രീണനവ്രതം ദശരഥാത്മജം ചാമമാശ്രയേ രഘുക്കുലോത്തൗശിക്തം പേതീവിതം कपि सहायकं जाबणान्तकं देशरथात्मजं जाममाश्रये महितशासनात्यस्य भारतं कृतयुगोपमाक्षेमपूरितं तमहमुद्रिता शेषजीविनम् दशरथात्मजं च्याममाश्रये मुकुटधारिणं पारिजेक्षणं तिलसुमोपमो तुङ्गनासिकं दशरथात्मजं त्याममाश्रये विशदसुस्मितं पन्यमालिनं सशरकार्मुकोत्पासि दुर्युगं कृशकडीतडं पीतवाससं दशरथात्मजं क्याममाश्रये अभयदाङ्घ्रिगं लक्ष्मणान्वितम् जनकजायुतं मारुति त्रिभुवनप्रियं क्ष्यामसुन्दरं दशरथात्मजं त्याममाश्रये सुरमुनीश्वरब्रह्मकीर्तितं वरुणसूनुना चादिवर्णितम् अमितसद्गुणं पुरुषोत्तमं दशरथात्मजं त्याममाश्रये निहतदुष्कृतं साधुरक्षकं नियतधार्मिकाचारशिक्षकं निखिलभिष्टपक्षेमकाङ्क्षितम् देशरथात्मजं त्याममाश्रये अखविनाशनं यर्कथामृतं सुखवितायकं मुक्तिसाधकं परमधर्मणा चाश्रयं च तं देशरथात्मजं त्यामाश्रये श्रीरामदशकं भक्त्या योगायत्यनुवासरम् श्रीरामचन्द्रकृपया सोऽस्नुते शाश्वतं सुखम्